ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ प्रथमं दशकं श्रीभगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् एवं दुर्लभ्यवस्तुन्नपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति वथ जनः क्षुद्रतैव स्फुटेयम् एते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः सत्त्वै यत्तत्परह्व्यामपरिकलनतो निर्मलन्तेन तावद्भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वाद्यदच्छादितपरसुखचिद्गर्भ निर्भासरूपम् तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिषु भगतमे निर्मल ब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलासेव भूमन् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यम् तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्य संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधाति स्वमहिमविभवाकुण्ठवैकुण्ठरूपम् तत्ते प्रत्यक्षधाराधरललितकलायावलीकेलिकारम् लावण्यस्यैकसारम् सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्कलीला निलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतर भवकेदावः जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मध्याभिजाने नो चेज्जीवकथौ वा मधुरतरमिदं त्वद्वपुच्छिद्रसार्द्रम् नेत्रैः श्रोत्रैः च पीत्वा परमरससुधां पोथिपुरे रमेरन् नम्राणां सन्निधत्ते
सततमपि पुरस्तैर्नभ्यर्थितानप्यर्थान् कामानजस्रम् वितरति परमानन्दसान्द्रम् गतिं च इत्थन्निःशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं क्षुद्रन्तं चक्रवाटीद्रुमभिलषति व्यर्थमर्दिव्रजोऽयम् कारुण्यात् काममन्यन् ददति खलु परेष्वात्मदत्वौ विशेषात् ऐश्वर्यादिशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं वैयुच्यैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः स्वञ्चात्मा रामये वेत्यतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनम् विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैक्षोपगीतम् अङ्गासङ्गा सदा श्रीरखिल विदति न क्वापि ते सङ्गवार्ता तद्वा तारागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि प्रथमं दशकं समाप्तम् अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि कालान्तरम् कारुण्याकुलनेत्रमात्रहसितोल्लासं सुनातापुटम् कण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपौ वनमाल्यहारपटलश्रीवत्सदीपं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कितः श्रीमद्बाहु चतुष्कदसङ्गतगदा शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्छितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदामूर्तिं तवाचिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरम् त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकम् उष्णादि विष्णो विभो तत्ताधुं मधुरात्मकं तव वपु सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तिष्वपि तेनास्यावत कष्टमच्युत विभो त्वद्रूपमानोज्ञकः प्रेमस्थैर्यमयाद चापलबला चापल्यवातोदभूत् लक्ष्मीस्तावकरामणीयकहृदैर्वेयं परे स्वस्तिरेत्यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरः एवं भूतमनोज्ञता न वसुधा निष्यन्दसन्दोहनम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम्
सत्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् कर्मज्ञानमयभृतोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिनिःश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभा निष्कामन्नियतस्वधर्मचरणम् यत्कर्मयोगाभिधम् तद्दूरेत्यफलै यदौपनिषदज्ञानोपलभ्यम् पुनः तत्त्वव्यक्ततया सुदुर्गमतरम् चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततम् स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याचर्य निर्यन्मला बोधे भक्तिपथे तवाप्युचितता मायान्ति किं तावता क्लिष्ट्वा तर्कपथे परन्तव वपुर्ब्रह्माख्यमन्ये पुनः चित्तात्मत्वं मृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयम् सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्वती सद्यसिद्धिकरी जयध्यै विभो सैवास्तु मे त्वत्पदः प्रेमः प्रौढिरसार्द्रता द्रुततरम् वातालयाधीश्वर द्वितीयं दशकं समाप्तम् अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममुम् अहं धन्यान् मन्ये समधिगतसर्वाखिलहिताम् गदक्लिष्टं कष्टं तव चरणसेवा रसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो गुरुदयाम् भवत्पादाम्बोजस्मरणरसिको नाम निवहाम् अहं गायं कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृताम् मदीयक्लेशोऽखः प्रशमनदशा नाम कियती न के लोकेऽस्मिन् न निशमयितोऽकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्ति सस्वैरम् सततपरिनिर्भातपरचित् सदानन्दाद्वैतप्रसरपरिमग्ना किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमये अशेषक्लेशौखन्न खलु हृदि
सन्देहकनिका न चेद्व्यासस्योक्तिस्तव च वचनं नैगमवचः भवेन्मिथ्यारत्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसा किमप्यारूढा चेत् अखिलपरितापप्रशमने पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलम् महानन्दाद्वैतम् दिशति किमतः पाध्यमपरम् विधूय क्लेशान् मे पुरुचरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी नयनमथते पादतुलसी परिघ्राणे घ्राणम् श्रवणमपि ते चारुचरिते भूताद्युव्याति प्रसभचलिते मामकः हृदि त्वदीयन्तद्रूपम् परमसुखचिद्रूपमुदीयात् उदञ्चद्रो माञ्चो गलितबहुहर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडापरिभवान् मरुद्गेहाधीशा त्वयि खलु पराञ्चोऽपि सुखिनः भवस्नेही सोऽहम् सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरदगदभारम् प्रशयमन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमना किमुक्तेर्भूयोभिस्तव हि करुणायावदुदय दहन्तावद्देवा प्रहितविविधार्थप्रलपितः पुरः क्लुप्ते पादे वरद तव नेष्यामि दिवसां यथा शक्तिव्यक्तं नतिनुति निषेवा विरचयन् तृतीयं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते